ാരായണീയം ദശകം ഫിഫ്റ്റി ത്രീ മോക്ഷാബ്ദിരാകീത്യം ജഗദാം പദേ ബഹുഗണ്ഡ പയോ മനോജ്ഞം ഉപേക്ഷ്യ വത്സ വനമുത്സവേന പ്രാവർത്തോ ഉപക്രമസ്യാനോ ഗുണൈവ സേയം मरुत्पुरादीश तव प्रवृत्तिः कृतेव दीर्णः तदेव देवाः पदास्तदायत् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन्सुखेन श्रीतामनाम्न स्वसगस्य वाचा मोदादगातेनुग गानम् त्वम् उत्तालताली निवहे त्वदुक्त्या फलेन तूदेत बलेन दोर्भ्यां मृदुःकरश्चाप्यपतत्पुरस्तात् बलोत्करो बलोत्करोतेनुग दानवोऽपि समुत्यदोदैनुग बालनेहं कदं वदं तैनुग मध्यकुर्वे इदीव मत्वा ध्रुवमक्रजेन सुरौकयोत्तारम् अजीगनस्त्वं तदीयभृत्या नभिजम्बुकत्वेन उपागदानक्रज संयुदस्त्वं जम्बूफलानीव तदा निरस्तः तालेषु गेलन् भगवन्निरास्तः विनिग्नदीत्वय्यत जम्बुकौघम् सनामकत्वात् वरुणस्तदानीम् पयाकुलो जम्बुक नाम देयम् श्रुतिप्रसिद्धम् मन्ये तवावदारस्य फलम् मुरारे सञ्जातमत्येदि सुरैर्नुदस्त्वम् सत्यं फलम् जाद मिहेतिहासी बालैः समं ताल फलान्यपुङ्क्ताः मधुत्र वसृन्ति बृहन्ति दानी फलानि मेदो ब्रवृन्ति भुक्त्वा तृप्तैश्च तृप्तैर्भवनं बलौकम् वहत्पिराकाः खलु पालगैस्त्वम् हतो हतो तेनुग इत्युपेत्य फलान्यदत्पिर्मधुराणि लोकैः जयेति जीवेति नुतो विभो मरुत्पुरादीश्वर पाहिरोहात् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा